नमस्ते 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 गणपतये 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 नमस्ते गणपतये नमस्ते गणपतये नमस्ते गणपतये नमस्ते गणपतये नमस्ते गणपतये नमस्ते गणपतये त्वमेव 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 प्रत्यक्षम् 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 त्वमेव प्रत्यक्षम् त्वमेव प्रत्यक्षम् त्वमेव प्रत्यक्षम् त्वमेव प्रत्यक्षम् त्वमेव प्रत्यक्षम् त्वमेव प्रत्यक्षम् तत्त्वमसि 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 त्वमेव प्रत्यक्षम् त्वमेव प्रत्यक्षम् तत्त्वमसि तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् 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 कर्तासि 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 त्वमेव केवलम् त्वमेव केवलम् कर्तासि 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 त्वमेव केवलम् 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 कर्तासि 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 कर्तासि
त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि फर्स्ट कर्तासि सेकंड धर्तासि ध त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि कर्तासि धर्तासि हर्तासि कर्तासि कर्तासि धर्तासि कर्तासि हर्तासि कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि ॐ नमस्ते गणपतये ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि त्वमेव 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 सर्वम् त्वमेव सर्वं There is difference. त्वमेव त्वमेव This is first time. This one is not like this. त्वमेव त्वमेव straight. त्वमेव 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 केवलं हर्तासि त्वमेव केवलं हर्तासि Now straight. त्वमेव सर्वम् त्वमेव सर्वं त्वमेव सर्वं खल्विदम् त्वमेव सर्वं खल्विदम् त्वमेव सर्वं खल्विदम् त्वमेव सर्वं खल्विदम् खल्विदम् खल्विदं खल्विदम् खल्विदं त्वमेव सर्वं खल्विदम् त्वमेव सर्वं खल्विदम् त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि खल्विदं ब्रह्मासि खल्विदं ब्रह्मासि खल्विदं ब्रह्मासि खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं
खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि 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 त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् त्वं साक्षात् त्वं साक्षात् त्वं साक्षात् त्वं साक्षादा त्वं साक्षादा त्वं साक्षादात्मा त्वं साक्षादात्मा त्वं साक्षादात्मा त्वं साक्षादात्मा त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं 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 त्वं साक्षादात्मासि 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 नित्यं त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं त्वं साक्षादात्मासि नित्यं ॐ नमस्ते गणपतये नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं कर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं साक्षादात्मासि नित्यं Together. Namaste Ganapataye Tvameva
प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं त्वमेव straight त्वमेव not त्वमेव straight त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् Together it's त्वमेव सर्वं कल्विदं. Here if you chant little fast त्वमेव then it will come त्वमेव. Here we have to have a little break, but here त्वमेव straight त्वमेव त्वमेव सर्वं त्वमेव सर्वं त्वमेव. That is a break. त्वमेव त्वमेव two. Here त्वमेव together. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् त्वं साक्षादात्मासि नित्यम् त्वं साक्षादात्मासि नित्यम्. Together then finish. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम्